नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अस्मिन् वर्षे मार्च मासं यावत् समापन्नायां स्वास्थ्यपरिशोधनायां विपण्यां गुणरहितानि व्याजयुक्तानि च 1,15,330 कास औषधानि अधिकृताः दृष्टवन्तः सन्ति। येषु च व्याज औषधेषु 45,200 औषधानि परिपूर्णतया व्याजानि च इति विषयः अत्यन्तं गौरवयुक्तः इति केन्द्र स्वास्थ्यसहमन्त्री श्रीमती अनुप्रिया पटेल राज्यसभायां प्रास्तौत्। मध्यप्रदेशराज्ये व्याज कास औषधानि संसेव्य मृतानां छात्राणां कृते CPM राज्यसभा नेतुः जॉन ब्रिटास् महोदयस्य प्रश्नानां प्रत्युत्तरवेलायामेव मन्त्री इत्थम् उवाच। अतीतवर्षे 1,00,000 उपरि स्वास्थ्य औषधानां प्रतिरूपादेव ईदृशानि व्याजानि स्वास्थ्य औषधानि अधिकृताः निगृहीताः सन्ति। रष्या उक्रेन् राष्ट्रयोः अतीतचतुर्वर्षपर्यन्तं यावत् सम्पत्स्यमानस्य मिथः युद्धस्य पश्चात्तले परिसमाप्त्यर्थं यत्नं कुर्वन्तं डोनाल्ड ट्रम्प महोदयं प्रति रष्या प्रेसिडेण्ट् व्लाडिमिर् पुटिन् विमुखः भवति इति वार्ता प्रचरति। ट्रम्प महोदयस्य दूतः श्री स्टीव् विट्कोफ्, श्री ट्रम्प महोदयस्य जामाता जारेड् कश्नर् महोदयश्च एतदर्थं कुजवारे रष्या राजधान्यां मोस्को नगरे 5 वादनं यावत् कृतचर्चायां पुरोगतिः न अजायत। रष्या राष्ट्रेण अभियाजनदेशाः यदि उक्रेन् राष्ट्रं दीयन्ते तर्हि एव समाधानविषये निर्णयः भविष्यति इति रष्यन् प्रेसिडेण्ट् श्री व्लाडिमिर् पुटिन् प्रास्तौत्। धन्यवादः।